ीरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदुः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सत्कदिः सत्कृदिः सत्ता सद्बुधिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वाशु निलयो नलः दर्भः दर्पदो दृप्तो दुर्धरोदापराजितः विश्वमूर्तिर्महामूर्तिर्तीर्थमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः सदाननः एको नैकर्कवक्किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो कृदाशीरसलच्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकत्रिक् सुमेधामेधजोधन्यः सत्यमेधाधराधरः तेजो वृषोद्युदिधरः सर्वशत्रप्रदाम्बरः प्रक्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाक्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिगा शुभांगो लोकशारङ्गस्तुदन्तुस्तन्दुवर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताकमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसन शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाकृतो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांसोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः चित्तश्चत्रुजित् चत्रुतापनः न्यक्रदो दुम्बरो स्वत्तश्चाणूरान्ध्रनिषूदनः सहस्राजित् सप्तजिह्वः सप्तैदा सप्तवाहनः अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृतस्थूलो गुणभृन्निर्गुणो महान् अत्रुतस्वात्रुतस्वाश्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वशगो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होरुह प्रियकृत्प्रीतिवर्धनः विगायशगधिर्ज्योतिस्फुरुषित्कुदुविग्भुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोकृजः अनिर्विन्नस्तः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोकृजः अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनधमः कपिलः कविरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रम यूर्जितशासनः सप्ताधिकः सप्तसगः शिशिरः सर्वरीकरः अक्रूरः पेसलो दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो वीदभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिगा पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः आनन्तरूपो नन्दश्रीजितमन्युर्भयापगः चतुरष्ट्रो कबीरात्मा विदिशो व्यादिशो दिशग अनादिर्भूर्भुवो लक्ष्मी सुविरो रुचिरांगदः जननो जन जन्मादिर्भीमो भीम पराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणव प्रणः प्रमाणं प्राणनिलय प्राणप्रत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिकः भूर्भुवस्सस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञान्तभृद्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानसामगायिनः देवकी नंदन श्रेष्ठा सितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री सार्गधन्वा गदाधरः रदाङ्गवाणि रक्षोभ्यः सर्वप्रकरणायुधः श्री सर्वप्रकरणायुध ओं नमः इति
वनमाली गदी शार्ङ्गी शङ्गी चक्री चणन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शार्ङ्गी शङ्गी चक्री चणन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शार्ङ्गी शङ्गी चक्री चणन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु श्री नारायणाय